अथाष्टसप्ततितमः सर्गः। अथ यात्राम् समीहन्तम् शत्रुघ्नो लक्ष्मणानुजः भरतम् शोकसन्तप्तमिदम् वचनमब्रवीत्। गतिर्यः सर्वभूतानाम् दुःखे किम् पुनरात्मनः। स रामः सत्त्वसम्पन्नस्त्रिया प्रव्राजितो वनम्। बलवान् वीर्यसम्पन्नो लक्ष्मणो नापयोऽप्यसौ। किम् न मोचयते रामम् कृत्वापि पितृनिग्रहम्। पूर्वमेव तु विग्राह्यः समवेक्ष्य नयानयौ। उत्पथम् यः समारूढो नार्या राजावशम् गतः। इति सम्भाषमाणे तु शत्रुघ्ने लक्ष्मणानुजे। प्राग्द्वारे भूत्तदा कुब्जा सर्वाभरणभूषिता। लिप्ता चन्दनसारेण राजवस्त्राणि बिभ्रती। विविधम् विविधैस्तैस्तैर्भूषणैश्च विभूषिता। मेखलादामभिश्चित्रैरन्यैश्च वरभूषणैः। बभासे बहुभिर्बद्धा रज्जुभिरिव वानरी। ताम् समीक्ष्य तदा द्वास्थो भृशम् पापस्य कारिणीम्। गृहीत्वा करुणम् कुब्जाम् शत्रुघ्नाय न्यवेदयत्। यस्याः कृते वने रामोऽन्यस्तदेहश्च वः पिता। सेयम् पापानृशंसा च तस्याः कुरु यथामति। शत्रुघ्नश्च तदाज्ञाय वचनम् भृशदुःखितः। अन्तःपुरचरान् सर्वानित्युवाच धृतव्रतः। तीव्रमुत्पादितम् दुःखम् भ्रातॄणाम् मे तथा पितुः। यथा सेयम् नृशंसस्य कर्मणः फलमश्नुता। एवमुक्त्वा च तेनाशु सखी जनसमावृता। गृहीता बलवत्कुब्जा सा तद्ग्रहमनादयत्। ततः सुभृशसन्तप्तस्तस्याः सर्वः सखीजनः। क्रुद्धमाज्ञाय शत्रुघ्नम् व्यपलायत सर्वशः। आमन्त्रयत कृत्स्नश्च तस्याः सर्वः सखीजनः। यथायम् समुपक्रान्तो निःशेषम् नः करिष्यति। सानुक्रोशाम् वदान्याम् च धर्मज्ञाम् च यशस्विनीम्। कौसल्याम् शरणम् यामः साहिनोऽस्ति ध्रुवा गतिः। स च रोषेण संवीतः शत्रुघ्नः शत्रुशासनः। विचकर्ष तदा कुब्जाम् क्रोशन्तीम् पृथिवीतले। तस्याम् ह्याकृष्यमाणायाम् मन्थरायाम् ततस्ततः। चित्रम् बहुविधम् भाण्डम् पृथिव्याम् तद्व्यशीर्यत। तेन भाण्डेन विस्तीर्णम् श्रीमद्राजनिवेशनम्। अशोभत तदा भूयः शारदम् गगनम् यथा। सबली बलवत्क्रोधात् गृहीत्वा पुरुषर्षभः। कैकेयीमभिनिर्भर्त्स्य बभाषे परुषम् वचः। तैर्वाक्यैः परुषैर्दुःखैः कैकेयी भृशदुःखिता। शत्रुघ्नभयसन्त्रस्ता पुत्रम् शरणमागता। तम् प्रेक्ष्य भरतः क्रुद्धम् शत्रुघ्नमिदमब्रवीत्। अवध्याः सर्वभूतानाम् प्रमदाः क्षम्यतामिति। हन्यामहमिमाम् पापाम् कैकेयीम् दुष्टचारिणीम्। यदि माम् धार्मिको रामो नासूयेन्मातृघातकम्। इमामपि हताम् कुब्जाम् यदि जानाति राघवः। त्वाम् च माम् चैव धर्मात्मा नाभिभाषिष्यते ध्रुवम्। भरतस्य वचः श्रुत्वा शत्रुघ्नो लक्ष्मणानुजः। न्यवर्तत ततो दोषात् ताम् मुमोच च मूर्च्छिताम्। सा पादमूले कैकेय्या मन्थरा निपपातः। निःश्वसन्ती सुदुःखार्ता कृपणम् विललापः। शत्रुघ्नविक्षेप विमूढसंज्ञाम् समीक्ष्य कुब्जाम् भरतस्य माता। शनैः समाश्वासयदार्तरूपाम् क्रौञ्चीम् विलग्नामिव वीक्षमाणाम्। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अयोध्याकाण्डे 8सप्ततितमः सर्गः।